अन्नदाता सुखी भव अन्नदाता सुखी भव देवराज्यसेव्यमानपावनाङ्ग्रिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्ति तं दिगम्बरम् काशिकापुरादिनाथकालभैरवं भजे भानुकोटिबास्परं भवाद्वितारकम्परं नीलकण्ठमीचितार्ददायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालवैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित् ण्डवप्रियं काशिकापुरादिनाथ कालभैरवं भजे मुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहेम किङ्किनीलसड्घटिं काशिकापुरादिनाथ कालभैरवंभजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्ण वर्णशेषपाशोभिताङ्गमण्डलं काशिका पुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं करालदं करालदंष्टमोक्षणं काशिकापुरादिनाथ कालभैरवंभजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं च पतिं काशिकापुरादिनाथ काल भैरवं कालभैरवाष्टकं पटन्ती ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोपकोपतापनाशनं ते प्रयान्ति कालभैरवाग्निसन्निधिम्नराध्रुवं ते प्रयान्ति कालभैरवाग्निसन्निधिम्नराध्रुवं ते प्रयान्ति कालभैरवाग्निसन्निधिम्नराध्रुवम्